अथ निर्देहागमस्थलम् देहिनोऽपि परात्मत्वा देहिनोऽपि परात्मत्वा भाविनो निरहङ्कृते भाविना निरहङ्कृतेः निरस्तदेह धर्मस्य निरस्तदेहधर्मस्य निर्देहागम उच्यते निर्देहागम उच्यते गलिते ममता हन्ते गलिते ममता सारभ्रमकारणे भ्रम कारणे हन्ताम् प्रविष्टस्य परा हन्ताम् प्रविष्टस्य कुतो देहः कुतो रतिः कुतो देहः कुतो रतिः गलिते ममता गलिते ममतान्ते संसारभ्रमकारणे संसारभ्रमकारणे परा हन्ताम् प्रविष्टस्य पराहन्तां प्रविष्टस्य कुतो देहः कुतो रतिः कुतो देहः कुतो रतिः केवले निष्प्रपञ्चौघे केवले निष्प्रपञ्चौघे गम्भीरे चिन्महो दधौ गम्भीरे चिन्महो दधौ निमग्नमानसो योगी निमग्नमानसो योगी कथं देहं विचिन्तयेत् कथं देहं विचिन्तयेत् अपरिच्छेद्यमात्मानम् अपरिच्छेद्यमात्मानम् चिदंबरमिति स्मरन् चिदंबरमिति स्मरन् देहयोगेऽपि देहस्थैः देहयोगेऽपि देहस्थैः विकारैर्न विलिप्यते विकारैर्न विलिप्यते अखण्ड संविदाकारम् अद्वितीयं सुखात्मकम् अद्वितीयं सुखात्मकम् परमाकाशमात्मानम् परमाकाशमात्मानम् मन्वानः कुत्र मुह्यति मन्वानः कुत्र मुह्यति उपाधि भेदा उपाधि भेदा दृश्यन्ते चैकवस्तुनि दृश्यन्ते चैकवस्तुनि स्य मतिः सोऽयम् इति यस्य मतिः सोऽयम् कथं देहमितो भवेत् कथं देहमितो भवेत् भेदबुद्धिः <attraction> समस्तानां <accent> भेदबुद्धिः समस्तानाम् परिच्छेदस्य कारणम् परिच्छेदस्य कारणम् अभेद बुद्धौ जातायम् अभेद बुद्धौ परिच्छेदस्य का कथा परिच्छेदस्य का कथा शिवोऽहमिति यस्या ोऽहमिति यस्यास्ति भावना सर्वगामिनी भावना सर्वगामिनि तस्य देहेन सम्बन्धः तस्य देहेन सम्बन्धः कथं स्यादमितात्मनः कथं स्यादमितात्मनः इति निर्देहागमस्थलम्